द्वादश आदित्यध्यानश्लोकाः। दाता दाता कृतस्थली हेतिर्वासुकी रथकुन्मुने पुलस्यस्तुम्बिरुरिति मधुमांसं नयत्यमि। दाता शुभस्य मे दाता भूयो भूयोऽपि भूयसः रश्मिजालसमाश्लिष्टः तमस्तोमविनाशनः। अर्यमा पुलहो तौजाः प्रहेति पुञ्जिकस्थली नारदः कच्चनीरश्च नयं त्येते स्म माधवं मेरुशृङ्गातरचर कमलाकर बान्धवः अर्यमा तु सदा भूत्यै भूयस्यै प्रणतस्य मे। मित्रः मित्रोत्रिः पौरुषेयोत तक्षको मेनकाः रतस्वन इति ह्येते शुक्तमासं नयत्यमि। निशानिवारणपटुः उदयाद्रिकृताश्रयः मित्रोऽस्तु मम मोदाय तमस्तोमविनाशनः। वरुणः वसिष्ठो हरुणो रम्भा सहजन्यस्तथाहुः शुक्रश्चित्रस्वनश्चैव शुचिमासं नयन्त्यमि। सूर्यस्यन्दनमारूढ अर्चिमाली प्रतापवान् कालभूतः कामरूपो ह्यरुणः सेव्यते मया। इन्द्रः इन्द्रो विश्वावसुः श्रोता एलापत्रस्तताङ्गिराः पम्लोचा राक्षसे सोवर्यो नभो मासं नयन्त्यमि। सहस्ररश्मिसंवीतम् इन्द्रं वरदमाश्रये शिरसा प्रणमाद्यद्य श्रेयो वृद्धिप्रदायकं। विवस्वानुग्रहसेनश्च व्याघ्र आसारणो भृगुः अनुम्लोचा शङ्खपालो नभस्याख्यं नयत्यमि। जगन्निर्माणकर्तारं सर्वदृग्व्याप्ततेजसं नमोग्रहमहादीपं विवस्वतं नमाम्यहं। त्वष्टा रुचिकतनयः कम्बलाख्यस्तिलोत्तमा ब्रह्मोपेतोत शतजित् धृतराष्ट्र इशम्बरा। त्वष्टा शुभाय मे भूयात् शिष्टाबलिनिषेवितः नानाशिल्पकरो नानाधातुरूपः प्रभाकरः। विष्णुः विष्णुरश्वतरो रम्भा सूर्यवचाक्ष सत्यजित् विश्वामित्रो मकापेत ऊर्जमासं नयत्यमि। भानुमण्डलमध्यस्थं वेदत्रयनिषेवितं गायत्री प्रतिपाद्यं तं विष्णुं भक्त्या नमाम्यहम्। अंशुमन् अतांशुः कश्यपस्ताश्च ऋतसेनस्ततोर्वशी विद्युच्छत्रुमहाशङ्कः सहोमासं नयत्यमि। सदा विद्रावणरतो जगन्मङ्गलदीपकः मुनीन्द्रनिवहस्तुल्यो भूतिदोषुर्भवेन्मम। भगः स्फूर्जोरिष्टनेमिः ऊर्न आयुश्च पञ्चमः ककोटकः पूर्वचित्तिः पौषमासं नयन्त्यमि। तिथिमासऋतूनां च वत्सरायनयोरपि घटिकानां च यः कर्ता भगो भाग्यप्रदोऽस्तु मे। पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा धृताची गौतमश्चेति तपोमासं नयत्यमि। पूषातोषाय मे भूयात् सर्वपापापनोदनात् सहस्रकरसंवीतः समस्ताशान्तरान्तरः। पर्जन्यः ऋतुवाचाः भरद्वाजः पर्जन्यः सेनजित् तथा विश्वश्चैरावतश्चैव तपस्याख्यं नयत्यमि। प्रपञ्चं प्रतपन् भूयो वृष्टिभिर्मार्दयन् पुनः जगदानन्दजनकः पर्जन्यः पूज्यते मया। ध्याये सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुः धृतशङ्खचक्रः।